सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। आशयः तु इत्थम्। पूर्वं कश्चन निरीश्वरवादी आसीत्। भगवान् बुद्धः तम् उपसर्प्य, देवः सर्वत्र अस्ति, सः एव जगतः कर्ता, सर्वस्य कारयिता च, अतः तस्मिन् श्रद्धा करणीया इति अबोधयत्। अन्यदा कदाचित् पूजया एव समग्रं दिनं यापयन्तं कश्चित् सः उपादिशत्, भोः, किम् एतादृश्या पूजया? परित्यज्यताम्, जनानां सेवां कुरु, दीनेषु देवं पश्य इति। उभयप्रसङ्गे अपि शिष्यः आनन्दः पार्श्वे एव आसीत्। किमर्थम् आचार्यः एवं वदति? क्वचित् सः वदति देवे श्रद्धा करणीया इति, पुनः कदाचित् सः उपदिशति देवपूजां परित्यज्य इति। एतस्य किं तात्पर्यम् इति आचार्यः प्रष्टव्यः इति यावत् सः चिन्तयन् आसीत्, तावता कश्चन शिष्यः आगत्य बुद्धम् अपृच्छत्, भगवन्, देवस्य अस्तित्वविषये जनाः परस्परविरुद्धम् आशयं प्रकटयन्ति, कृपया भवान् वदतु, देवः अस्ति उत न इति। कस्मिंश्चित् कार्ये मग्नः बुद्धः किमपि उत्तरं न उक्तवान् एव। सः शिष्यः किञ्चित् कालं यावत् प्रतीक्षां कृत्वा अपि उत्तरम् अप्राप्य ततः निर्गतवान्। किञ्चिदनन्तरम् आनन्दः तम् अपृच्छत्, आचार्य, भगवान् अस्ति इति कदाचित् भवान् वदति, भगवतः पूजा मास्तु इत्यपि भवान् वदति, भगवतः अस्तित्वस्य विषये यदा कश्चन शिष्यः पृष्टम् आगतः तदा भवता किमपि उत्तरं न दत्तं, किमर्थम् एवम् इति। तदा बुद्धः विहस्य अवदत्, प्रथमः तु निरीश्वरवादी आसीत्, अतः एव मया सः बोधितः, भगवती अवश्यं विश्वासः करणीयः इति। द्वितीयः तु अन्धश्रद्धायाः दासः आसीत्, अतः मया सः सूचितः पूजां परित्यज्य इति। देवः समग्रे जगति भवति, न तु विग्रहमात्रे इति तेन अवगन्तव्यम् आसीत्, अतः मया सः तथा उक्तः। तृतीयः तु संशयात्मा, अन्येषां वचनेषु श्रद्धां करोति सः, देवः अस्ति वा न वा इति तेन स्वप्रयत्नेन ज्ञातव्यम् आसीत्, अतः एव मया तस्य प्रश्नस्य उत्तरं न दत्तं। सः सत्यान्वेषणं प्रवृत्तः भवतु इति मम इच्छा इति।